नमस्काराः सुहृदः सिद्धान्तकौमुद्याः द्वादिप्रकरणपाठे अद्य द्वादशाधिकशततमे भवतां सर्वेषां हार्दिकं स्वागतम् अस्ति। विगते पाठे संज्ञायाः कार्यकालत्वात् इत्यादि कारिकाः काश्चन व्याख्याताः। तत्र संज्ञायाः कार्यकालत्वात् इत्यादि कारिकाद्वयेन आचार्य माधव मतं विशदीकृतं। तदनन्तरं वस्तुतोऽङ्गस्य अवयवयोऽभ्यास इति वर्णनात् इत्यादि कारिकात्रिभिः स्वकीयं मतं विशदीक्रियते आचार्येण ग्रन्थकारेण। तथा हि माधवमतम् उक्तं यत् संज्ञायाः कार्यकालपक्षम् आश्रित्य तेन उच्यते यद् यत्र कृत्स्नस्य अङ्गस्य दुर्वचनं भवति तत्रैव पूर्वरूपस्य अभ्याससंज्ञायां स्वनबद्भावः इत्थं च भवति। कृत्स्नस्य अङ्गस्य द्वित्वं कुत्र भवति? यत्र धातुः एकाच् भवति। यत्र धातुः अनेकाच् अस्ति तत्र तु तस्य धातोः कस्यचन अवयवस्यैव अलादेः प्रथमस्य एकाचः अजादेस्तु द्वितीयस्य एकाचः द्वित्वं भवति। अतः तत्र पूर्वस्य अभ्याससंज्ञा सहकृत सन्वद्भाव दीर्घौ न भवतः। यथा ऊर्णुय धातोः ण्यन्तात् लुङि और्णुनवत् इत्यत्र न सन्वद्भावः, अतएव अभ्यासस्य दीर्घो न और्णुनुवत् इत्येव रूपम्। यतो हि तत्र अङ्गस्य एकदेशस्य नु शब्दस्य द्वित्वम् अस्ति। तथैव अर्थापि धातोः लुङि आर्तथपत् इति रूपम्। तत्रापि अभ्यासस्य सन्वद्भावात् इत्वदीर्घौ न भवतः। यतो हि तत्रापि अङ्गस्य एकदेशस्य द्वितीयस्य एकाचः थप् इत्यस्यैव द्वित्वं भवति। एवमेव तृतीयम् उदाहरणम् अस्ति चकास् धातोः। अनेकाच धातुः वर्तते, तस्मात् णिचि चकासि इति णयन्तात् लुङि चङ्परेण उपरतः सन्वद्भाव दीर्घौ न भवतः, अतएव अच चकासत् इति रूपं भवति। इदं माधवमतं वर्तते। किन्तु तत्र कांश्चित् दोषान् प्रदर्श्य वस्तुतोऽङ्गस्य इत्यादिभिः कारिकाभिः सिद्धान्तपक्षः समुपपाद्यते यत् यदि तथा मन्येत, किं मन्येत? यत्र कृत्स्नस्य अङ्गस्यैव द्वित्वं तत्रैव पूर्वस्य अभ्याससंज्ञा अभ्यासप्रयुक्तानि च कार्याणि भवन्ति। तदा तु उदाहृतेषु प्रयोगेषु पूर्वस्य अभ्याससंज्ञायाः अभावे यथा सन्वद्भावो न भवति, यथा दीर्घो न भवति, तथैव
हलादिः शेषोऽपि न स्यात्। यथा स्थानं यत्र कुहोश्चुः इति चुत्वं प्राप्तं तदपि न स्यात्। यत्र अभ्यासे चर्च इति जस्त्वचर्त्वे प्राप्ते तेपि न स्याताम्। इति एवं प्रकारकाः अनेके दोषाः आपद्येरन्। अतः तेषां दोषाणां परिहारार्थम् इदम् अपेक्षितं यद् एतादृशे विषये यथोद्देशपक्षः आश्रयणीयः। यथोद्देशपक्षे आश्रिते च यथा सन्वल्लघुनिचङ्परे नगलोपे इति सूत्रव्याख्याने वृत्तौ उक्तमेव यत् अंगस्य इति अवयवषष्ठी वर्तते। अतः अंगावयवः यः अभ्यासः तस्य सन्बद्धभावो भवति। इत्येवं प्रकारकेण व्याख्यानेन सिद्ध्यति यत् पूर्वस्य अभ्याससंज्ञा तत्रापि भवति यत्र कृत्स्नस्य अंगस्य द्वित्वं भवति। किंच यत्र अंगैकदेशस्य प्रथमस्य वा द्वितीयस्य वा एकाचः द्वित्वं भवति तत्रापि पूर्वस्य उच्चारणस्य अंगसंज्ञा भवति। अतएव अंगसंज्ञा नहीं अभ्यास संज्ञा भवति। अतएव अभ्यास प्रयुक्तानि यानि कार्याणि हलादिः शेषः ह्रस्वः जस्तुचर्त्वे चुत्वम् इत्यादीनि सर्वाणि कार्याणि यथा सिद्ध्यन्ति अनेकाक्षु धातुषु तथैव तत्र सन्बद्धभावोऽपि भवति दीर्घश्चापि भवति। अतएव एतेषां मतेन ऊर्णु धातोः अण्यन्तस्य लुङि और्णुनुवत् इत्येव रूपम्। तत्र दीर्घो लघो इति अभ्यासे उकारस्य दीर्घो भवति। इत्वस्य तु प्रसंगो नास्ति यतोहि अभ्यासे अकारो नास्ति। इत्वं भवति संयतः इति सूत्रेण अभ्यासे अकारस्य। तत्र दीर्घः एव एको विधि प्रवर्तते और्णुनुवत् इति रूपम्। अर्थापि धातोः लुङि आर्तीथपत् अत्र अभ्यासस्य सन्बद्धभावेन संयतः इति त्वम् अपि भवति दीर्घो लघो इति इकारस्य दीर्घोऽपि भवति। अतः ग्रंथकृन् मतेन अर्थापि धातोः लुङि रूपं भवति आर्तीथपत्। माधव मते उक्तम् आर्तथपत् ग्रंथकृन् मतेन भवति आर्तीथपत्। तदेव उक्तम् वस्तुतो अंगस्यावयवो योऽभ्यास इति वर्णनात्। सन्वल्लघुनिचङ् परे नग्लोपे इति सूत्र व्याख्याने अंगस्य यः अभ्यासः स सन्वत् इति व्याख्यातम्। अंगस्य इति अवयव षष्ठी। अतः अंगस्य अवयवः यः अभ्यासः तस्य सन्बद्धभावो भवति। एतादृशं व्याख्यानं कृतमस्ति। तदनुसारम् अनेकाक्षु धातुषु एकस्य कस्यचन अवयवस्य द्वित्वे कृतेपि तत्र अभ्यास प्रयुक्तौ सन्बद्धभाव दीर्घौ भवतः। तेन ऊर्णौ दीर्घः। ऊर्णु धातोः अण्यन्तस्य लुङि अभ्यासे नु शब्दस्य दीर्घ आदेशो भवति। तत्र इत्वस्य प्रसंगो नास्ति। अर्थापयतौ द्वयं स्यात्। अर्थापि धातोः लुङि द्वयम् अर्थात् सन्बद्धभावेन संयतः इति त्वम् अपि असन्बद्धभाव विषयत्वात् दीर्घो लघो इति दीर्घोऽपि। इत्व दीर्घौ द्वावपि विधि प्रवर्तेते इति मन्महे वयं मन्यामहे। ग्रंथकृन् मतम् एतत् अयं सिद्धांत पक्षः। चकास्तौ तु भयमिदं न स्यात् स्याच्च व्यवस्थया। ऊर्णु धातोः प्रयोगे
अभ्यासस्य दीर्घः भवति। अर्थापि धातोः लुङि प्रयोगे अभ्यासस्य सन्बद्ध भावेन इत्वम् अपि दीर्घश्चापि भवति, नित्यं भवति, एकमेव तत्र रूपं भवति। किन्तु चकास धातोः ण्यन्तस्य लुङि अचचकासत् इत्यत्र कथं भविष्यति इदं रूपम् इति तु भवन्तः जानन्ति। चकास धातोः णिचि चकासि इति णन्तात् धातोः लुङि अडागमे तिपि च्लौ च्लेः स्थाने अणिश्रे द्रुसृभ्यः कर्तरि चङ् इति चङादेशे अचकास इ अ ति तेः इकार लोपे अचकास इ अ त णेरनिति इति णेर्लोपे अचकास अ त इत्यत्र चङि इत्यनेन द्वित्वं कर्तव्यम्। तद्द्वित्वं धातोः हलादित्वात् प्रथमस्य एकाचः, चकास इत्यत्र प्रथमः एकाच चक इति वर्तते, तस्य द्वित्वं भवति। अचक चकास अत पूर्वस्य अभ्यास संज्ञायां हलादिः शेषः इति हलादिशेषे ककार लोपे अच चकास अत अत्र अच चकास अत अत्र सन्बद्ध भावो भवति न वा भवति इत्व दीर्घौ भवतः न वा भवतः इत्ययं प्रश्नः अस्ति। तस्य उत्तरं दीयते पक्षद्वयेन। सन्वल्लघुनि झङ्परे नगलोपे इति सूत्र व्याख्याने पक्षद्वयम् उक्तम्, सूत्रस्य अर्थद्वयम् उक्तम्। स्मरन्तु अर्थद्वयम्। एकः अर्थः अंगसंज्ञा निमित्तं यत् चङ् परं णिः इति यावत् तत्परं यल् लघु तत्परः यः अंगस्य अभ्यासः स सन्बद्ध स्यात् णौ अग्लोपे असति इति एकः अर्थः। अर्थम् इमं घटयतु। अच चकास अत इत्यत्र चङ् अस्ति अकारः, तत्परः णिः अस्ति प्रत्ययलक्षणेन, तत्परे चङ्परे णौ यत् लघु तत् नास्ति। चङ्परे णौ परतः लघु नास्ति। च चकास इत्यत्र चङ्परे णौ किमस्ति? कास इत्यत्र ककारोत्तरवर्ती आकारः दीर्घः गुरुः, लघुर् नास्ति। चङ्परे णौ परतः लघोः अभावात् यः लघुः वर्तते का इति वर्णात् पूर्वः च इति वर्णः च इति अक्षरं तत्र अकारः लघुः वर्तते, किन्तु तस्य अचङ् परक णेश्च मध्ये कास इति व्यवधानं वर्तते। अतः चङ् परे णौ परतः अव्यवहितः लघुः नास्ति। तस्मात् कारणात् अर्थः अत्र न घटते। अर्थ घटना भावात् अभ्यासस्य सन्बद्ध भावो न भवति। सन्बद्ध भावस्य अभावे सन्यतः इत्वम् इदं न प्रवर्तते। सन्बद्ध भाव विषयाभावात् दीर्घो लघो इति दीर्घोपि न प्रवर्तते। इत्व दीर्घौ न भवतः तेन किं रूपं भवति? अच चकाशत् इत्येव। किन्तु पक्षान्तरं यदुक्तं सूत्रस्य द्वितीयः अर्थः यः उक्तः तस्मिन् अर्थे भवति सन्बद्ध भाव। कः अस्ति द्वितीयः अर्थः? द्वितीये अर्थे अंगस्य इति आवृत्तिं अस्वीकृत्य अर्थः कृतः चङ् परेणौ यदङ्गम्। अत्र अंग शब्देन प्रत्ययस्य आक्षेपः, अचङ् परत्वात् प्रत्यय विशेषस्य णेः आक्षेपः। अतः चङ् परेणौ इति अर्थः जातः। चङ् परेणौ यत् अंगम् तस्य अंगस्य यः अभ्यासः
स अभ्यासः यदि लघुपरः तर्हि तस्य अभ्यासस्य सन्वद् भावो भवति। इमम् अर्थम् अत्र घटयतु। अच चकास अत, अत्र चङ् परहणिः वर्तते, चङ् अस्ति अकारः, तत्परहणिः प्रत्ययलक्षणेन तत्परं यदङ्गम्, अङ्गम् अस्ति अच चकास, तस्य अवयवः यः अभ्यासः स वर्तते च, पूर्वः च शब्दः। स यदि लघुपरः, अभ्यासः यः च शब्दः, तस्मात् परः उत्तरखण्डे चकाश इत्यत्र च वर्तते, स लघुः अस्ति, अतः अभ्यासः अस्ति लघुपरः, तस्मात् कारणात् अयम् अर्थः घटितः सम्यक्तया। अर्थ संघटनात् अत्र अस्मिन् अर्थपक्षे किं भवति? अभ्यासस्य सन्वद् भावो भवति। सन्वद् भावेन सन्यतः इति अभ्यासस्य अकारस्य इत्वं भवति। किंच दीर्घो लघो इति सूत्रेण सन्वद् भाव विषयसत्वात् इकारस्य दीर्घोपि भवति। अतः रूपं किं सिद्ध्यति? अचीचकासत् इति रूपं सिद्ध्यति। अतः अत्र सन्वल्लघुनि इति सूत्रस्य व्याख्यान भेदेन अर्थ भेदेन एकस्मिन् अर्थे सन्वद् भाव दीर्घौ भवतः, अपरस्मिन् अर्थे सन्वद् भाव दीर्घौ न भवतः। कस्मिन् अर्थे सन्वद् भाव दीर्घौ भवतः? चङ् परेणौ यदङ्गम्, तस्य अवयवः यः अभ्यासः, स यदि लघुपरः तर्हि तस्य अभ्यासस्य सन्वद् भवति। अस्मिन् अर्थे सन्वद् भाव दीर्घौ भवतः। कस्मिन् अर्थे न भवतः? यदि अर्थः क्रियते अंगसंज्ञा निमित्तं यत् चङ् परमणिः तत्परं यल्लघु, अस्मिन् अर्थे न घटते। यतोहि चङ् परेणौ परतः लघुः नास्ति। कास् इति आकारः दीर्घः अस्ति, गुरुः अस्ति, दीर्घं गुरुसंज्ञं भवति। लघुः भवति ह्रस्वः, ह्रस्वं लघु। संयोगे गुरु, संयोगे परतः ह्रस्वम् अपि गुरुसंज्ञं भवति। दीर्घं च, दीर्घस्तु गुरुसंज्ञो भवत्येव। कास् इत्यत्र आकारः दीर्घः अस्ति, चङ् परेणौ परतः लघुः नास्ति। तस्मात् कारणात् अस्मिन् अर्थे सन्वद् भाव दीर्घौ न भवतः, इत्थं न भवति, दीर्घश्च न भवति। अतः अच चकाशत् इत्येव रूपं भवति। अर्थद्वय रूप पक्ष भेदेन इत्व दीर्घौ भवतः न च भवतः इति उक्तम्। चकास्तौ तु भयमिदं न स्यात्, स्याच्च व्यवस्थया, व्यवस्थया पक्षद्वयेन सन्वल्लघुनि चङ् परे इति सूत्रस्य यत् अर्थ विषये पक्षद्वयम् उक्तं, तत् पक्षद्वयेन किं भवति? एकस्मिन् पक्षे उभयम् इदं न स्यात्। प्रथमः यः अर्थः चङ् परेणौ यल्लघु, तस्मिन् अर्थे इदं द्वयं न स्यात्, न भवतः सन्वद् भाव दीर्घौ। अस्याच्च द्वितीयः यः अर्थः चङ् परेणौ यदङ्गम्, तस्मिन् पक्षे इदं द्वयं भवति इति व्यवस्था अस्ति। पक्षद्वयं कथं भवति? उच्यते णेर् विशेष्यं सन्निहितं लघुनि इति अंगमेव वा। चङ् परे इति पदं वर्तते सूत्रे, तत्र बहुव्रीहिः अस्ति। चङ् परः यस्मात् स चङ् परः, बहुव्रीहिः अन्य पदार्थे वर्तते। अन्य पदार्थ रूपेण णिः आक्षिप्यते। कथं णेः अर्थस्य लाभः इति सर्वं पूर्वं विशदतया व्याख्यातम्। तत्र णौ इत्यस्य विशेष्यं किम् इति चिन्तनीयम्। चङ् परेणौ, चङ् परेणौ किम्?
णौ इत्यस्य अन्वयः कस्मिन् विशेष्ये कर्तव्यः तत्र पक्षद्वयम् एकः पक्षः णेर्विशेष्यं सन्निहितं लघुनि इति सूत्रे एव यत् सप्तम्यन्तम् अन्यत् पदम् उपस्थितम् अस्ति तदस्ति लघुनि सन्बल लघुनि चङ् परे इति पदात् पूर्वं लघुनि इति पदम् अस्ति एतत् पदं सूत्रे सन्निहितं वर्तते अतः णौ इत्यस्य विशेष्यम् अस्ति लघुनि अतः अर्थो भवति चङ् परे णौ यत् लघु तत्परकः यः अंगावयवः अभ्यासः यदि एवं अर्थः क्रियते तदा अयम् अर्थः अच चकाशत् इत्यत्र न घटते अतः अस्मिन् पक्षे इत्वदीर्घौ न भवतः अयम् एकः पक्षः पक्षान्तरं किम् अंगम एव वा अथवा चङ् परे णौ इत्यस्य विशेष्यम् अधिकृतम् अंगम एव अस्ति अंगस्य इत्यस्य अधिकारः अस्ति चङ् परे णौ यत् अंगम तस्य अंगस्य अवयवः यः अभ्यासः स सन्वत् यदि एवं अर्थः क्रियते तदा तु घटते सूत्रार्थः चङ् परे णौ अंगम अस्ति अच चकाश तस्य अवयवः अभ्यासः च स च अभ्यास रूपः अस्ति लघुपरः तस्मात् परः अन्यः च शब्दः वर्तते स लघुः वर्तते तदा इत्वदीर्घौ भवतः इति अनया व्यवस्थया इत्वदीर्घौ एकस्मिन् पक्षे भवतः अन्यस्मिन् पक्षे न भवतः इति व्याख्या विकल्पस्य कैयटेनैव वर्णनात् अत्र प्रश्नः जायते यत् अर्थद्वयं कथं कृतं सन्बल लघुनि इति सूत्रस्य एक एव अर्थः क्रियताम् अर्थद्वयकरणे प्रमाणं किम् कस्मात् प्रमाणात् अर्थद्वय भेदः कृतः प्रमाणरूपेण उच्यते आचार्येण महामहोपाध्यायेन तत्र भवता कैयटेनैव अस्य सूत्रस्य व्याख्याद्वयं कृतम् अस्ति इति व्याख्या विकल्पस्य व्याख्यायाः अर्थस्य यः विकल्पः पक्षद्वय रूप भेदः सः कैयटेनैव प्रमाणभूतेन आचार्येण भाष्यकृत व्याख्यात्रा तत्र भवता कैयटेनैव अर्थद्वयम् इदं वर्णितम् अस्ति अतः इदम् अर्थद्वयं प्रमाणम् अस्ति तत् प्रमाणम् अधिकृत्य ज्ञातव्यं यत् इदम् अर्थद्वयम् अपि अस्माभिः स्वीकरणीयम् तत् स्वीकारेण अत्र अच चकाशत् अचि चकाशत् इति रूपद्वयं सिद्ध्यति पक्षभेदेन इदानीं णेः इत्यस्य सम्बन्धः आवृत्या अनगलोपे इत्यनेन सहापि क्रियते णौ अगलोपे असति तत्र प्रश्नः अत्र णेः इत्यस्य सम्बन्धस्य किं प्रयोजनम् अगलोपे असति इत्येव उच्यताम् णौ अगलोपे असति इति किमर्थम् उच्यते तस्य समाधानं क्रियते णेः अगलोपेऽपि सम्बन्धः णेः सम्बन्धः यथा चङ् परे इत्यनेन सह वर्तते अन्य पदार्थतया चङ् परे णौ तथैव णेः इत्यस्य सम्बन्धः तत्पदस्य आवृत्त्या अनगलोपे इत्यनेन अपि सह वर्तते अतः अर्थो भवति णौ अगलोपे असति सन्बद्धभावः कुत्र भवति यत्र णी निमित्तकः अगलोपो न भवति तदणी निमित्तकः इति कथनस्य किं प्रयोजनं प्रयोजनम् उच्यते अगिताम् अपि सिद्धये यत्र अगलोपः अस्ति किन्तु स्व अगलोपः अणी निमित्तकः नास्ति अपितु इत्व निमित्तकः अस्ति यथा अयमेव प्रकृतः कमु धातुः वर्तते कमु धातौ उकारः इत्संज्ञकः अतः तस्य लोपो भवति यस्य इत्संज्ञा तस्य लोपो भवति तस्य उकारस्य लोपे णिः निमित्तं नास्ति अयम् अनैमित्तिकः लोपः वर्तते एतादृशस्थले
अनगलोपे इति निषेधो मा भूत् इत्येतदर्थम् अत्रापि नौ इत्यस्य सम्बन्धः कृतः। यत्र णी प्रत्ययं निमित्तीकृत्य अगलोपो भवति तत्र तत्र विषये तस्मिन् धातौ इदं कार्यं न प्रवर्तते। सन्बल लघुनि इति सूत्रं न प्रवर्तते। यथा कथ वाक्य प्रबंधे पूर्वम् एव सूत्र व्याख्याने उदाहृतम् अच कथत् अत्र सन्बद्ध भावो न भवति इत्व दीर्घौ न भवतः। कुतः कथ इति धातुः अदन्तः अस्ति। तस्य अकारस्य णौ प्रत्यये परतः णिचि परतः अतो लोपः इति लोपो भवति। अकारः अस्ति अक्, तस्य लोपः अस्ति णि निमित्तकः। अतः णि निमित्तकः यः अगलोपः कथ इति धातोः अकार लोपः, तस्मिन् अकार लोपे सति अगलोपे सति तत्र सन्बद्ध भावो न भवति। अतः अभ्यासस्य इत्व दीर्घौ न भवतः। अतः किं रूपं जायते अचकथत्। अन्यथा यदि णौ अनगलोपे इति नोच्येत तदा तत्रापि स्यात् सन्बद्ध भावः, तर्हि रूपं स्यात् अचिकथत्। अचिकथत् इति न भवति। अत्र अनगलोपे इत्यनेन सह णेः इत्यस्य सम्बन्धे हेतुम् आह। यत्र अगलोपः णे निमित्तकः नास्ति तत्र अयं निषेधो न प्रवर्तताम् इत्यर्थम् णि शब्दस्य आवृत्त्या अत्रापि सम्बन्धः कृतः अस्ति। एवं प्रकारेण आसां सर्वासां कारिकाणां संक्षेपतया व्याख्यानं संजातम्। अद्य अत्रैव पाठविरामो विधेयः। ओम शांति शांति।